ओम मुनित्रयं नमस्कृत्य युक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हृदिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य स्वरप्रकरणं पठन्तः स्मः। अत्रापि साधारणस्वरप्रकरणम् आद्यं प्रकरणम् आरब्धम्। अस्य प्रथमः पाठः अस्माकं क्रमे सम्पन्नः अभूत्। तत्र सर्वादौ अस्माभिः सूत्रं पठितं पठ्यमानं वर्तते। अनुदात्तं पदमेकवर्जम्। अस्य सूत्रस्य विषये तत्र ग्रन्थकारेण उक्तं परिभाषेयं स्वरविधिविषया स्वरविधानविषयिणी एषा परिभाषा भवति इति। तत्र सूत्रार्थः दृष्टः। यस्मिन् पदे यस्योदात्तः स्वरितो वा विधीयते तमेकमचं वर्जयित्वा शेषं तत्पदम् अनुदात्ताच्कं स्यात् इति। तत्र गोपायतं नः इत्यत्र विचारः प्रचलति। तत्र यकारात् अकारः गोपाय इत्यत्र यकारात् अकारः धातोः इत्यनेन उदात्तः भवति। अन्ये ये स्वराः भवन्ति ते स्वराः अनुदात्तत्वम् अत्र प्राप्नुवन्ति। अतः गकारात् परतः विद्यमानः ओकारः किञ्च पकारात् परतः विद्यमानः आकारः अत्र अनुदात्तभूतः भवति। तम् इत्यत्र तु विद्यमानः यः अकारः सः आदौ तत्र तास्यनुदात्तेन गितदुपदेशाल् इत्यादि सूत्रद्वारा अनुदात्तत्वं भजते। तस्य च उदात्तादनुदात्तस्य स्वरितः इत्यनेन सूत्रेण स्वरितविधानं भवति इति तत्र उक्तम्। अपि च व्याख्यायामपि केचन विचाराः अस्माभिः तत्र पठिताः। नाम एकग्रहणं प्रकृते विधीयमानस्य उपलक्षणं भवति। तेन तवैचान्तश्च युगपतिति द्वयोः वर्जनम्। इन्द्रा बृहस्पति इत्यत्र देवता द्वन्द्वे च इति सूत्रेण पदद्वयस्यापि प्रकृतिस्वरे विधेये त्रयाणां वर्जनम्। ततः बृहस्पतिशब्दो हि वनस्पत्यादित्वात् आद्युदात्तः इति स्थितं। ततः गोपायतमिति गुप इत्यस्य धातोः इत्यन्त उदात्तः तत आयः प्रत्ययः आद्युदात्तश्च इति प्रत्यये स्वरेणाद्युदात्तः। ततः सनाद्यन्ताः इति धातुसंज्ञायां धातोः इति यकारात् अकारः उदात्तः। स च प्रागुक्तयोः उदात्तयोः सतोः पश्चात्प्रवृत्तित्वात् सतिशिष्टः अतः बलवान्। तस्य अनुदात्तौ सुप्पितौ इत्यनेन अनुदात्तेन शबकारेण सह अतो गुणेति पररूपे कृते एकादेशे उदात्तेनोदात्तः इत्युदात्तः। नाम सः उदात्त एव भवति इति भावः। थसस्तमादेशः तस्य तास्यनुदात्तेन गितदुपदेशात् इत्यनेन अदुपदेशात् परत्वात् अनुदात्तत्वं तस्य उदात्तादनुदात्तस्य इति स्वरितः। नन्वत्र तमिति स्वरितमाश्रित्य अनुदात्तं पदमेकवर्जम् इति परिभाषया शेषनिघातः स्याद् इति चेन्मैवम्। कुतः न यथोद्देशपक्षाश्रयणेन इयं परिभाषा त्रिपाद्यान् न प्रवर्तते इति एतावत् पर्यन्तं च व्याख्याभागं वयं पठितवन्तः। अयं साधारणस्वरप्रकरणस्य तत्र प्रथमः पाठः अस्माकं क्रमे सम्पन्नः अभूत्। अधुना तावत् साधारणस्वरप्रकरणस्य अस्मत्क्रमे द्वितीयः पाठः आरब्धः भवति। तत्र चिन्तनं विधेयम्। नाम यः विचारः प्रवर्तमानः वर्तते तत्रैव अस्माभिः अग्रे इतोपि विचारः अधुना क्रियते। तत्र उक्तं नन्वत्र तमिति स्वरितमाश्रित्य अनुदात्तं पदमेकवर्जमिति परिभाषया शेषनिघातः स्यात् इति शङ्कितं खलु। ततः उक्तम् इति चेत् नैवं तथा न शङ्कनीयं। कुतः
यथोद्देशपक्षाश्रयणेन इयं परिभाषा त्रिपाद्यां न प्रवर्तते त्रिपाद्याम् एषा परिभाषा न प्रवर्तते कुतः तत्र कारणं कथयति इत्यत्र ज्ञापकं नाम यथोद्देशपक्षमाश्रित्य अस्याः परिभाषायाः त्रिपाद्यां प्रवृत्तिर्न भवति यतः अनुदात्तं किमिति चेत् उदात्तादनुदात्तस्य स्वरितः इति षष्ठाध्यायस्य चतुर्थे पादे खलु सूत्रं तेन अत्र स्वरितविधानं तम् इत्यत्र कृतं वर्तते खलु अतः तमाश्रित्य अत्र शेषनिघातः इति वक्तुं न शक्यते एषा परिभाषा षाष्ठी एषा परिभाषा अनुदात्तं पदमेकवर्जम् इति त्रिपाद्यां न प्रवर्तते तत्र ज्ञापकं तव्यतस्थितिकरणं यतो नावः इति च नाम तव्यत्तव्यानीयरः इत्यत्र तव्यत् इति तव्यत् त इति तत्र तित्करणं यद् कृतं वर्तते तत् अपि च यतो नावः इति च यत् सूत्रं वर्तते तत् सूत्रं च प्रकृते ज्ञापकं भवति इत्युच्यते तत्र यतो नावः इति सूत्रं यदि पश्यामः तस्य अर्थो भवति यत् प्रत्ययान्तस्य द्व्यचः आद्युदात्तः नावं विना इति उच्यते तद् सर्वम् अग्रे अस्माभिः पठिष्यते अपि च तित् स्वरितम् इति अपि विधानं त्रिपाद्यामेव यद्यपि वर्तते तत्र तित् प्रत्ययस्य आदिस्वरः स्वरितः भवति इत्यर्थः उच्यते तदिदं ज्ञापकं कथं भवति इति चेत् यदि अनुदात्तं पदमेकवर्जम् इति त्रिपाद्यामपि प्रवर्तेत तर्हि तित्स्वरितम् इत्यत्र स्वरविधानं क्षन्तव्यं तव्यतः तित्करणेन यत् स्वरितविधानं तित्स्वरितम् इत्यनेन त्रिपाद्यां विद्यमानेन एव स्वरेण उच्यते तद् यतो नावः इत्यनेन च सूत्रेण तत्र प्रत्ययविधानं यदुच्यते तत् नाम उदात्तादनुदात्तस्य स्वरितः इत्यनेनैव तत्र अभीष्टस्य प्रत्ययस्य लाभः स्यात् तस्मात् तव्यतः तित्करणं तदर्थं तित्स्वरितम् इति कथनं यतो नावः इत्यादि कथनं च व्यर्थं स्यात् अतः तस्य सार्थक्यार्थम् अत्र उच्यते यत् तव्यतः तित्करणं यतो नावः इति यत् सूत्रं तत्र अभीष्टस्वरार्थम् आरब्धं तदेव प्रकृते ज्ञापकं भवति यत् तद् अनुदात्तं पदमेकवर्जम् इति त्रिपाद्यां न प्रवर्तते इति अहं चिन्तयामि अत्र विशेषेण इतोपि चिन्तनमपेक्षितं भवितुम् अर्हति कदाचित् अस्य रहस्यस्य विमोचनं गच्छताकालेन अग्रे अपि स्यात् परन्तु मूले अनुक्तोपि अयं विषयः अत्र स्वप्रज्ञया यावत् शक्यम् अवगन्तुं यत्नः कर्तव्यः तत्र दोषः वा भवतु चिन्ता नास्ति गच्छताकालेन कदाचित् अग्रे अस्य ज्ञापकस्य नाम अत्र ज्ञापकद्वयं यद् प्रदत्तम् एतद् ज्ञापकद्वयस्य इतोपि विशेषेण तत्र चर्चा स्यात् अस्तु तर्हि तत्र मूले या पङ्क्तिः दत्ता नाम गोपायतन्नः एतदनन्तरं या पङ्क्तिः अस्माभिः पूर्वमपि पठिता नाम अत्र नाम गोपायतम् इत्यत्र सनाद्यन्ताः इति धातुत्वे धातुस्वरेण यकारात् उकारः शिष्टम् अनुदात्तं नाम अन्यद् यद् तत्र अवशिष्यते नाम उदात्तं वर्जयित्वा अन्ये ये स्वराः तत्र अवशिष्टाः सन्ति तेषां तत्र अनुदात्तत्वं भवति इति भावः सम्यक् इदानीं प्रकृते अग्रिमा या पङ्क्तिः अथवा अग्रे प्रकृते यद् वार्तिकं खलु उच्यमानं वर्तते तत्र तस्य अवतरणिकात्वेन अस्माभिः विषयः अवगन्तव्यः वर्तते नाम अत्र अवतरणिका द्रष्टव्या वर्तते पश्यन्तु प्रकृते गुप् आय
इत्यवस्थायां गुप आय इत्यत्र नाम शपमपि यदि स्वीकुर्मः गुप आय गोपाय गुप आय इति शपमपि तत्र यदि स्वीकुर्मः, यतः तत्र एकादेशे उदात्तेन उदात्तः, सम्यक्, नाम तत्र परतः विद्यमानस्य अनुदात्तः अपि उदात्तधर्ममेव प्राप्नोति, सम्यक्। तर्हि तत्र यः गोपाय इत्यत्र यकारात् अकारः धातोः इत्यनेन उदात्तः खलु विहितः, स एव प्रकृते किमर्थः स्वीकृतः, नाम तमेकम् उदात्तं स्वीकृत्य अन्ये तत्र शेषनिघातत्वेन परिगणिताः, नाम अन्ये अनुदात्ताः भवन्ति इत्युक्तम्। तत्र गुप् इत्यत्र विद्यमानः यः उकारः वर्तते तम् उदात्तं स्वीकृत्य अन्येषां शेषनिघातः किं न शक्यते स्म वा, नाम अन्ये तत्र अनुदात्ताः भवितुं नार्हन्ति वा, अथवा आय इत्यत्र प्रत्यये आद्युदात्तश्च इत्यनेन आ इति यः उदात्तः स्वीकृतः तस्य आ इत्येतस्य परिगणनं कृत्वा अन्ये ये स्वराः सन्ति तेषां किम् अनुदात्तत्वं भवितुं नार्हति वा। गोपाय इत्यत्र यकारात् परतः विद्यमानः अकारः एव अत्र कुतः गृहीतः, तञ्च गृहीत्वा अन्ये अत्र अनुदात्ताः, नाम गो इत्यत्र ओ, पा इत्यत्र आ, एते अन्ये अनुदात्ताः कुतः विहिताः, नाम प्रकृते यकारात् यः अकारः अस्माभिः उदात्तः स्वीकृतः तम् उदात्तं स्वीकृत्य अन्ये ये स्वराः वर्तन्ते तेषाम् अनुदात्तत्वं स्वीकृतं, तर्हि अन्ये नाम गुप् इत्यत्र उकारः, आय इत्यत्र आकारः, तयोः कश्चन अन्यः अन्यतरः अत्र स्वीकर्तुं शक्यते किल उदात्तत्वेन, अतः तत्र तं स्वीकृत्य अन्येषाम् अनुदात्तत्वं तत्र विधातुं शक्नुमः खलु, यतः तत्र किमुक्तं यस्मिन् पदे यस्योदात्तः स्वरितो वा विधीयते, अस्मिन् पदे तु गुप् इत्यत्र गकारात् उकारः अपि तत्र उदात्तः वर्तते, पुनश्च आय इत्यत्र आ इत्यपि उदात्तः वर्तते, तर्हि अनयोः कञ्चन एकं स्वरं स्वीकृत्य तमेकं स्वरं वर्जयित्वा तस्य वर्जनं कृत्वा शेषं तद्पदम् अनुदात्ताचकं स्यात्, अन्यस्य अनुदात्तत्वं कुर्याम, अर्थात् उदाहरणाय नाम तत्र एवं चिन्तयामः, गो इत्यत्र यः ओकारः वर्तते अथवा उकारः, सः अनन्तरं गुणं प्राप्नोति, उकारः वर्तते, तस्य वयम् उदात्तत्वं स्वीकुर्मः, तम् एकं वर्जयित्वा पकारात् परतः विद्यमानः आकारः तम् अनुदात्तं कुर्मः, सम्यक्, यकारात् अकारमपि अनुदात्तं कुर्मः, अथवा पा इत्यत्र विद्यमानः यः आ तम् उदात्तं परिगृह्य अथवा उदात्तत्वेन तस्य परिगणनां कृत्वा गो इत्यत्र ओकारस्य अनुदात्तत्वं यकारात् अकारञ्च अनुदात्तं विदद्मः, परन्तु तथा न भवति। अत्र यकारात् अकारः यः वर्तते तस्य एव प्रकृते परिगणनं भवति, तदुच्यते। किमुच्यते? तदर्थमत्र वार्तिकम् उच्यते, नाम अस्य विषयस्य प्रतिपत्त्यर्थं नियमः क्रियते, नाम यः कोऽपि स्वरः उदात्तः तम् एकम् उदात्तं स्वीकृत्य अन्ये सर्वेपि अनुदात्ताः भवितुम् अर्हन्ति, अथवा पर्यायेण अत्र ग्रहणं स्यात्, आदौ यकारात् अकारम् उदात्तं गृहीत्वा अन्ये अनुदात्ताः स्युः, ततः अपरस्मिन् स्थाने पकारात् आकारम् उदात्तं स्वीकृत्य अन्ये अत्र अनुदात्ताः स्युः, अथवा गुप् धातौ विद्यमानः यः उकारः तम् उदात्तं स्वीकृत्य अन्ये अनुदात्ताः स्युः इति एषः यः विषयः सः तादृशी एषा अव्यवस्था प्रकृते न स्यात्, तदर्थं प्रकृते इदम् अत्र वार्तिकम् उच्यमानं वर्तते। सतिशिष्टस्वरबलीयस्त्वम् अन्यत्र विकरणेभ्यः इति वाच्यम् इत्युच्यते। तन्नाम प्रकृतवार्तिकस्य अर्थः अधुना अवगन्तव्यः, नाम
प्रकृते आदौ सामान्यतया उच्यते, ततः परं व्याख्यातारमनुसृत्य अग्रे द्रक्ष्यामः। सति शिष्टस्वरं सति शिष्टस्वरबलीयस्त्वं नाम प्रकृते शिष्टस्वरबलीयस्त्वं भवति इति। केभ्यः? विकरणेभ्यः। अन्यत्र नाम तत्र विकरणेभ्यः अन्यत्र इति उच्यते। विकरणविषयेण विकरणेभ्यः अन्यत्र नाम विकरणप्रत्ययान् त्यक्त्वा शिष्टस्वरः यः भवति सः बलवान् भवति। अर्थात् विकरणप्रत्ययः यदि क्वापि शिष्टस्वरः लभ्यमानः वर्तते, सः न विकरणप्रत्ययरूपं शिष्टस्वरं विहाय अन्यः यः शिष्टस्वरः भवति सः बलवान् भवति। शिष्टस्वरः नाम यस्य स्वरस्य उपदेशः क्रियते सः शिष्टस्वरः भवति। तत्र अस्य विषयस्य इतोपि स्पष्टता अस्माभिः व्याख्याने प्राप्स्यते। तेन किं? तेन पश्यन्तु अग्रे स्पष्टतया कथयति। मूलमेव सद्यः पश्यन्तु, सद्यः व्याख्यायां मास्तु अवतरणं। तेन उक्तोदाहरणे, उक्तमुदाहरणं किमत्र उच्यमानं वर्तते? गोपायतम् इत्यस्ति। उक्तोदाहरणे गुपेः धातुस्वरः नाम गुप् धातुः यः वर्तते तस्य धातुस्वरः कः? उदात्तः खलु। आयस्य प्रत्ययस्वरश्च धातोः इत्यनेन गुप् इत्यत्र उकारः उदात्तः कृतः। आय इत्यत्र आकारः यः अस्ति सः आद्युदात्तश्च इत्यनेन प्रत्ययस्वरः सः आदिस्वरः उदात्तः कृतः, आद्युदात्तत्वं कृतम्। एवं खलु। आयस्य प्रत्ययस्वरश्च न शिष्यते नाम सः तत्र शिष्टः स्वरः न परिगण्यते, परन्तु तत्र शिष्टः स्वरः कः परिगण्यते इति चेत् यकारात् अकारः यः वर्तते सः अत्र परिगण्यते इति अस्ति। नाम सः बलवान् भवति। तद् भवन्तः उपरि अपि पश्यन्तु, यदा व्याख्यायां गतपाठे व्याख्यायाम् अस्माभिः पठितं खलु। नाम तत्र आदौ उक्तं धातोः इति उदात्तः भवति गुप इत्यत्र उकारः, ततः आद्युदात्तश्च इत्यनेन प्रत्ययस्वरेण आय इत्यस्य आ इति उदात्तः भवति, ततः सनाद्यन्ता धातवः इति धातुसंज्ञायां धातोः इति यकारादकारः उदात्तः भवति। एवं खलु। स च उक्तयोः उदात्तयोः सतोः नाम तौ द्वौ तत्र भवतः पश्चात् प्रवृत्तित्वात् नाम पश्चात् प्रवृत्तिम् अर्हति सः स्वरः कः? यः पुनः धातोः इत्यनेन इत्यस्य प्रवृत्त्या नाम एकत्र तु मूलधातुः अस्ति गुप्, अपरत्र गोपाय इति धातुः समग्रः वर्तते, अतः गोपाय इत्यत्र पुनः पश्चात् प्रवृत्त्या आगतः यः स्वरः सः शिष्टः भवति, अतः सः बलवान् भवति। सम्यक्। तस्य बलवत्ता कथनाय इदं वचनम् अस्ति। किं? सतिशिष्टस्वर बलीयस्त्वम् अन्यत्र विकरणेभ्यः इति वाच्यं। नाम सति स्वरे नाम सति अन्यस्मिन् स्वरे शिष्टस्वरबलीयस्त्वं नाम पश्चात् प्रवृत्त्या लब्धः यः स्वरः सः शिष्टस्वरः भवति। अस्य लक्षणमपि कथयिष्यते व्याख्यात्रा। यस्मिन् सति शिष्यते नाम पूर्वं तस्मात् पूर्वम् अन्ये स्वराः सन्ति, पुनः यः शिष्टः भवति सः शिष्टस्वरः भवति, स च बाधकः भवति। एवं खलु। शिष्टस्वरबलीयस्त्वं नाम तस्य बलीयस्त्वं भवति, सः स्वरः बाधकः भवति, अतः पश्चात् अत्र प्रवृत्तिम् अर्हति यः स्वरः सः शिष्टस्वरः भवति। अतः सति अन्यस्मिन् स्वरे अस्य बलीयस्त्वं भवति, अतः अस्य एव प्रकृते शिष्टस्वरत्वेन परिगणनत्वं क्रियते। अतः तादृशम् एव एकं शिष्टस्वरम् आदाय अन्ये ये स्वराः भवन्ति तेषां स्वराणाम् अनुदात्तत्वं भवति। तत् साक्षात् उक्तं। पश्यन्तु, भ्रमः एव नास्ति मूले। तेन उक्तोदाहरणे गुपेः धातुस्वरः आयस्य प्रत्ययस्वरश्च न शिष्यते, अपि तु अन्ते यः प्रवृत्त्या आगतः स्वरः स एव स्वरः शिष्यते। तं स्वरं तस्य स्वरस्य एव बलीयस्त्वं भवति, स एव स्वरः तत्र शिष्टस्वरत्वेन परिगण्यते। तस्य परिगणनं कृत्वा अन्ये ये स्वराः पूर्वम् उदात्ताः जाताः भवन्ति तेषाम् अनुदात्तत्वं भवति इति एतेन नियमेन तत्र एतादृशः कामचारः नाम तदेव यथेष्टता या अत्र प्रवृत्ता आसीत्, यत् तत्र
यकाराद् अकारः एव उदात्तः कुतः ग्राह्यः, अन्येपि उदात्तस्वराः भवन्ति, तेषु यं कमपि उदात्तम् आदाय शेषनिघातं कुर्मः इति एषा अव्यवस्था या जायमाना आसीत् तस्याः अत्र उपायः वार्तिककृता एतेन वचनेन सतिशिष्टस्वरबलीयस्तु मन्यत्र विकरणेभ्यति वाच्यम् इत्यनेन वचनेन प्रकृते उपायः अस्माकं कृते प्रदर्शितः। समीचीनम्। इदानीम् आगच्छामः व्याख्यां प्रति। किं कथयति व्याख्याता? सतिशिष्टेति यो हि यस्मिन् सतिशिष्यते सः सतिशिष्टः तस्य बाधको भवति इत्यर्थः। यथा गोपाय इत्यत्र सर्वान्ते प्राप्तः, सर्वान्ते विहितः वर्तते, सः प्रकृते सः पूर्वं विद्यमाने स्वरद्वये प्रवृत्तः वर्तते इति भावः। पूर्वनाम गुप् इत्यत्र उकारः, आय इत्यत्र च आ इति, तस्य बाधकः भवति। एतच्च सतिशिष्टस्य बाधकत्वं न्यायसिद्धं, न बाधकत्वम् इदं न्यायसिद्धं वर्तते। तथा हि कथयति उदात्तस्वरितविधिभिः एकवाक्यताम् आपन्नया अनया शेषनिघातः क्रियते, तत्र उत्सर्गस्य अपवादस्य च चरमाया प्राप्तिः। अनया नाम आपन्नया अनया इति अनया प्राप्त्या इति प्राप्तिः, प्राप्त्याः विशेषणं तद् वर्तते। पुनः पश्यन्तु। तथा हि नाम न्यायसिद्धमिदं कथं वर्तते इति कथयति। उदात्तस्वरितविधिभिः एकवाक्यताम् आपन्नया अनया नाम अनया प्राप्त्या, यथा प्रकृते आदौ अस्माभिः गुप् इत्यत्र आदौ गुप् धातोः एव उकारः स्वरः भवति, ततः आ इति स्वार्थे प्रत्ययः क्रियते, तस्य आ इति आद्युदात्तः भवति, ततः सनाद्यन्तधातवः इत्यनेन धातुत्वं क्रियते, ततः धातुत्वात् तस्य अन्ते विद्यमानः स्वरः यः वर्तते सः तत्र उदात्तः भवति, एवं खलु। अतः एतादृश एकवाक्यता तत्र काचित् जायते। आपन्नया अनया प्रक्रियया अथवा क्रियया इति तत्र अवगमनाय योजनीयं। शेषनिघातः क्रियते, तत्र उत्सर्गस्य अपवादस्य वा चरमा या प्राप्तिः, उत्सर्गप्रत्ययो वा अथवा अपवादप्रत्ययो वा तस्य अन्तिमा, चरमा नाम अन्तिमा या प्राप्तिः, तत्र अस्याः उपस्थाने पूर्वा प्रवृत्तिर्बाध्यते। नाम अस्याः उपस्थाने, अस्याः तत्र स्थितौ पूर्वा या प्रवृत्तिः वर्तते तस्याः बाधः भवति। तर्हि तत्र गोपायतम् इत्यत्र तथैव अस्ति खलु। आदौ धातुस्वरः, तदनन्तरं प्रत्ययस्वरः, तदनन्तरं पुनः सनाद्यन्ता धातवः इत्यनेन यद्धातुत्वं भवति, पुनः तत्र सर्वान्ते धातुस्वरः एव आयाति। अतः तस्य एव प्रकृते बलीयस्त्वं भवति, प्रवृत्तिः भवति इति भावः। पूर्वाप्रवृत्तिः च बाध्यते। तद्यथा औपगवत्वम् इत्यत्र अणप्रत्यये, उपगुशब्दात् अणि सति उपगोः पत्यमिति औपगवशब्दः सिद्धः भवति खलु। पुनः तस्मात् तस्य भावस्तोत्रौ इत्यनेन त्वप्रत्ययः क्रियते, औपगवत्वम् इति साध्यते खलु। अणप्रत्यये त्वप्रत्यये, तर्हि उपगु इति मूलप्रकृतिः वर्तते, तदनन्तरम् अणप्रत्ययः वर्तते, तदनन्तरं त्वप्रत्ययः वर्तते। त्वप्रत्यये च आद्युदात्तश्चेति प्रवर्तमानं प्रत्ययश्चेत् तस्य आदिस्वरः उदात्तः भवति, स्वस्य एव प्रथमप्रवृत्तिं बाधते। सम्यक्। तर्हि तत्र अणप्रत्यये अपि आद्युदात्तश्चेति भवति कुतः, यतः सः प्रत्ययः वर्तते। त्वप्रत्यये अपि आद्युदात्तः इति भवति कुतः, यतः सः प्रत्ययः वर्तते। सम्यक्। स्वस्य एव प्रथमं प्रवृत्तिं बाधते। तर्हि प्रथमः अण इति यः आद्युदात्तः जातः तस्य बाधः त्व इत्यत्र आद्युदात्तविधानेन क्रियते। द्वितीयप्रवृत्त्या लक्ष्यं परिनिष्ठापयति इति दिक्। नाम द्वितीयप्रवृत्त्या तत्र लक्ष्यस्य तत्र परिनिष्ठितत्वं भवति। नाम अयं निर्णयः क्रियते, नाम अस्य परिगणनं भवति, अन्ये च निघाताः नाम अनुदात्ताः भविष्यन्ति इति भावः। समीचीनम् इति निदर्शनमपि प्रदत्तम्। अग्रे किं कथयति व्याख्याता तदपि पश्यामः। ननु सति शिष्टः स्वरः, नाम सति अन्यस्मिन् स्वरे
अथवा सत्सु अन्येषु स्वरेषु शिष्टः स्वरः बलीयः तर्हि बलीयः इति न वक्तव्यम् अत्र व्याख्यातुः प्रमादः बलीयान् इति वक्तव्यम् यतः स्वरशब्दः पुल्लिङ्गे खलु अतः यदि शिष्टः स्वरः बलीयान् तर्हि शिष्टत्वात् विकरणस्वरोऽपि बलीयान् स्यात् अत्रापि बलीयः इति असङ्गतं लिखितमस्ति बलीयः इति नपुंसकलिङ्गे भवति बलीयः बलीयसी बलीयांसि पुल्लिङ्गे तु बलीयान् बलीयांसौ बलीयांसः इत्येवं भवति सम्यक् अस्तु किं कथयति पुनः पश्यन्तु यदि सति शिष्टः स्वरः नाम इदानीम् अत्र दलकृत्यम् उच्यमानं वर्तते मूले उक्तं खलु अन्यत्र विकरणेभ्यः इति खलु उच्यमानं वर्तते नाम विकरणप्रत्ययान् त्यक्त्वा सम्यक् तर्हि कथयति यदि शिष्टस्वरः बलीयान् तर्हि शिष्टत्वात् विकरणस्वरोऽपि यदि कश्चन तत्र विकरणस्वरः अपि शिष्टत्वं भजते सः अपि बलीयान् स्यात् ततः पूर्वं प्रवृत्तानां स्वराणाम् अपेक्षया सम्यक् खलु तथा च गृणीत इत्यादि मध्योदात्तं पदं स्यात् नाम गृणीत इति यद् वर्तते तत्र मध्योदात्तता स्यात् सम्यक् यतः गृणीत इत्यत्र विकरणप्रत्ययः कः अस्ति श्ना एवं खलु तत्र प्रकृते गृणीत इत्यत्र गृधातोः इदं क्रियापदं भवति गृणीतः प्रथमपुरुषस्य द्विवचने इदम् अयं प्रयोगः भवति तर्हि तत्र शिष्टत्वात् विकरणस्वरोऽपि बलीयः स्यात् नाम यः विकरणस्वरः वर्तते क्षन्तव्यं बलीयान् स्यात् सम्यक् यतः श्ना इति कश्चन प्रत्ययः खलु वर्तते अतः प्रत्यये विद्यमानः तत्र यः स्वरः वर्तते सः आद्युदात्तत्वं तत्र प्राप्नुयात् एवं खलु परन्तु एषः मध्ये अस्ति श्ना इति कृत्वा तस्य मध्योदात्तत्वं स्यात् कथयति गृणीत इति मध्योदात्तं पदं स्यात् अत आह अन्यत्रेति एवं खलु नाम तत्र मूले एव उक्तं खलु अन्यत्र विकरणेभ्यः इति वाच्यं समीचीनं तत्र कथयति अस्य नाम अन्यत्र विकरणेभ्यः इति यदुक्तं तस्य अर्थमपि कथयन् अस्ति किं कथयति सतिशिष्टोऽपि विकरणस्वरः प्रत्ययस्वरं न बाधते इत्यर्थः विकरणस्वरः यदि शिष्टस्वरः क्वचित् वर्तते शिष्टस्वरपरिपाटी यथा अस्माभिः गोपायतम् इत्यत्र दृष्टा प्रत्ययस्वरं न बाधते नाम प्रत्ययस्वरस्य बाधं न करोति इति भावः तदा दलकृत्य इतोपि स्फुटी भविष्यति अन्यत्र इति किम् इति यदा गृणीत इत्यत्र कथयिष्यति तदा इतोपि स्फुटी भविष्यति अत्र च ज्ञापकं तासेः परस्य लसार्वधातुकस्य अनुदात्तविधानम् एवं खलु इदानीम् इदं यदि ज्ञापकम् अवगन्तव्यम् अस्माभिः तदर्थं सामान्येन सार्वधातुकमनुदात्तमन्यमङोः इत्यस्य सूत्रस्य अर्थः ईषद् अवगन्तव्यः कौमुद्यां किमुक्तम् अस्मात् परं लसार्वधातुकम् अनुदात्तं स्यात् तर्हि तत्र किं सूत्रार्थः समग्रतया द्रष्टव्यः चेत् कथं तासेः अनुदात्तेतः ङितः अकारान्तोपदेशाच्च शब्दात् परं लसार्वधातुकम् अनुदात्तं च भवति नुङिङि इति नाम तत्र अह्निमङोः इत्युक्तं खलु नुङि ङित्येभ्य इति एताभ्यां परं वर्जयित्वा इति तत्र उच्यते सम्यक् तर्हि पश्यन्तु प्रकृतमनुसरन्तु यद्यपि इदं सूत्रम् अस्माभिः अग्रे पठिष्यते तथापि सामान्येन तत्र व्याख्यातुः पङ्क्तेः अवगमनाय किञ्चित् अस्य सूत्रस्य अर्थः वा अस्माभिः द्रष्टव्यः किं कथयति अत्र च ज्ञापकम् अत्र ज्ञापकं क्व नाम सतिशिष्टः अपि विकरणस्वरः प्रत्ययस्वरं न बाधते इत्यर्थः इति यदुक्तं तत्र उच्यते अत्र च ज्ञापकं तासेः परस्य लसार्वधातुकस्य अनुदात्तविधानम् एवं खलु
कथं कथयति तथा हि यद्यपि लावस्थायां तासिर्विधीयते तथापि लकारमात्रापेक्षत्वात् अन्तरङ्गेषु परेषु च लादेशेषु कृतेषु पश्चात् तासिरिति तत्स्वरस्य सतिशिष्टत्वात् शेषनिघातेनैव सिद्धेः अनर्थकं स्यात् नाम शेषनिघातेनैव तत्र अनुदात्तत्वं भवति अतः अनुदात्तविधानं निरर्थकं स्यात् अतः निरर्थकं सत् इदम् अनुदात्तविधानं ज्ञापयति यत् शिष्टस्वरः विकरणस्वरः अस्ति चेदपि प्रत्ययस्वरं न बाधते एवं खलु तस्य प्रयोजनं तु गृणीत इत्यादिषु वर्तते किञ्च तत्र तासेः परस्य लसार्वधातुकस्य अनुदात्तविधानस्यापि प्रकृते सार्थक्यं भवति इति भावः इति अत्रत्यः कश्चन विशेषः नाम वार्तिककृता यद् इदम् उक्तं किम् अन्यत्र विकरणेभ्यः इति वाच्यं तत्र तदपि सूत्रकारेण स्वयमेव ध्वनितं वर्तते स्वयमेव ज्ञापितं वर्तते इति भावः समीचीनम् एवञ्च तत्र अन्येभ्यः नाम अन्यत्र विकरणेभ्यः वाच्यम् इत्येतस्य विशेषेण प्रयोजनानि वर्तन्ते गृणीत इत्यत्र तु अस्ति एव तच्च वयम् अधुना पश्यन्तः स्मः व्याख्याता कथयति गृणीत इति अन्तोदात्तं पदं नाम इदं पदम् अन्तोदात्तं वर्तते तत्र मूलतः गृ इति धातुः भवति एवं खलु तस्य अन्तोदात्तता भवति केन तत्र धातोः इत्यनेन सूत्रेण ततः प्रकृते श्ना इति विकरणप्रत्ययः वर्तते तस्य न इति अवशिष्यते ईत्वम् इत्यादिकं सर्वं नाम रूपसिद्धिविषये वयं जानीमः तत्र श्ना इति यः विकरणप्रत्ययः वर्तते सः आद्युदात्तः वर्तते गृ इति अन्तोदात्तत्वं वर्तते श्ना इति आद्युदात्तत्वं वर्तते आद्युदात्तश्च इत्यनेन सम्यक् ततः लोट्लकारे इदं भवति नाम लोट्लकारः भवति तस्य स्थाने तदेव सिप्थस्थ थ स्थाने त इति आदेशः भवति एवं खलु थस्थस्थमिवान्तान्तन्तामः त इति प्रत्ययस्वरः भवति अयं प्रत्ययस्वरः यः वर्तते सः अपि आद्युदात्तः वर्तते सम्यक् मूले तत्र ग्रन्थकारेण किमुक्तं गृणीत इति अन्तोदात्तं पदं नाम अत्र अन्ते विद्यमानः यः स्वरः वर्तते सः अन्तः भवति नाम तस्य उदात्तत्वं भवति यद्यपि यदा वयं तं प्रत्ययमेव केवलं परिगणयामः तदा तु आद्युदात्तश्च इत्यनेन तत्र उदात्तत्वं भवति एव सम्यक् प्रकृते सति शिष्टस्वरः श्ना इत्येतस्य आकारः वर्तते एवं खलु यस्य चापि अस्माभिः आद्युदात्तश्च इत्यनेन आद्युदात्तत्वं विहितं वर्तते कुतः यतः प्रकृते आदौ वयं धातुं गृह्णीमः धातोः वयं प्रत्ययविधानं कुर्मः सम्यक् लट् तस्य स्थाने त तस्य स्थाने थ तस्य स्थाने त इति भवति ततः अनन्तरं खलु तत्र श्ना इति विकरणप्रत्ययः आयाति अतः गोपायतम् इत्यत्र गोपाय इत्यत्र यथा सर्वान्त्यसनाद्यन्ताधातवः इत्यस्य प्रवृत्तिः जाता तद्वत् प्रकृते अपि श्ना इति विकरणप्रत्ययः धातोः प्रत्ययस्य च अनन्तरं मध्ये आगत्य तिष्ठति इति कृत्वा तस्य शिष्टस्वरत्वं वर्तते एवं खलु चरमा प्रवृत्तिः तत्र स्वरस्य वर्तते अन्तिमा प्रवृत्तिः अतः शिष्टस्वरत्वं तत्र वर्तते समीचीनम् इदानीं यदि तत्र गृणीत इत्यत्र यदि एतं शिष्टस्वर नाम अयं शिष्टस्वरः त इति प्रत्ययं प्रबाध्य प्रवर्तते नाम अस्य एव परिगणनं यदि स्यात् श्ना इत्यत्र विद्यमानस्य एव अन्तिमप्रवृत्तित्वेन ग्रहणं भवेत् नाम शिष्टस्वरत्वे सति अयं यदि स्वस्य एव परिगणनं कारयेत्
तर्हि अस्य एकस्य उदात्तत्वेन स्वीकारे सति अन्यस्य निघातः नाम अनुदात्तविधानं भवति स्म। ततः चेत् गृणीतः इत्यत्र तः त इत्यत्र गृणीतः नैव, एतद् लोटि वा गृणीतः इति मूले तु दृष्ट्वा ज्ञायते इदं पदं लोटि न, परन्तु तत्र लटि एव वर्तते। तसि परतः अयं प्रयोगः साधितः, अत एव सस्य ऋत्वविसर्गे सति तत्र विसर्गस्य श्रवणं जायमानम् अस्ति खलु। एवम् अस्तु, तर्हि तस् इत्यत्र यः वर्तते तस्य त इत्येतस्य अनुदात्तविधानं स्यात्, परन्तु तत्र उक्तम् अन्तोदात्तं पदम् इदं वर्तते इति स्पष्टतया एव उक्तं वर्तते। अतः प्रकृते किं क्रियते इति चेत् यः श्ना इति विकरणप्रत्यय नाम शिष्टस्वरत्वं भजते चेदपि सः अन्यस्य बाधकत्वेन न तिष्ठति। किमुक्तं सति शिष्टस्वरबलीयस्त्वम् अन्यत्र विकरणेभ्यः नाम विकरणेभ्यः अन्यत्र एव अस्य बलीयस्त्वं भवति। विकरणत्वेन यदि अयं शिष्टस्वरः वर्तते तर्हि तु अस्य बलीयस्त्वं न भवति इति भावः। अतः अस्य तत्र परिगणनम् एव न भवति इति कृत्वा अन्यस्य अनुदात्तत्वमपि न भवति इति भावः। सम्यक्। तेन कारणेन प्रकृते तप्रत्ययस्य यः स्वरः भवति तस्यैव बलीयस्त्वं भवति। अत्र एकवारं व्याख्याता किं कथयन् अस्ति तदपि पश्यामः। अत्र तास्यनुदात्तेन गितुदुपदेशाल्ल सार्वधातुकमनुदात्तमन्यमनोः इति लसार्वधातुनिघातः न। कुतः? अदुपदेशात् तपरकरणात् श्ना प्रत्ययस्य अदन्तत्वाभावात्। तदिदं नाम अस्याः पङ्क्तेः समन्वयनं प्रकृते कथम् इति चेत् तदर्थं तास्यनुदात्तेन गितुदुपदेशात् इत्यादि सूत्रम् अग्रे पठिष्यते। ततः परम् एषा पङ्क्तिः इतोपि स्फुटा भविष्यति। आम्, सामान्येन यः सूत्रार्थः अस्माभिः अधुना पठितः तत्र तस्य अवगमनं यदि सामान्येन कृतं चेदपि अदुपदेशः नाम प्रकृते लसार्वधातुकनिघातः अत्र न भवति। कुतः? अदुपदेशात् प्रकृतिश्ना इति अकारान्तत्वं न भजते खलु, तस्य तु आकारान्तत्वं भवति। अतः तस्य प्रकृते प्रवृत्तिः नास्ति। अग्रे कथयति तिङः इति निघातस्तु न, नाम तेन प्रकृते निघातः नाम अनुदात्तत्वं न भवति। कुतः? तस्य निषेधः उक्तः वर्तते यद्वृत्तां नित्यम् इति निषेधात्। सम्यक्। ततः कथयति सः हि व्यवहितेऽपि प्रवर्तते, सः व्यवहिते सत्यपि प्रवर्तते एव। तत्सर्वं तिङः इति सूत्रं यद्वृत्तान्नित्यमिति सूत्रं यदा पठिष्यामः तदा अयं विषयः इतोपि स्फुटतां यास्यति। समीचीनम्। अग्रे किं कथयति स एव इति मूले उक्तं खलु, नाम आदौ अन्यत्र इति किं यज्ञमभिवृधे गृणीतः। सम्यक्। अत्र सति शिष्टोऽपि श्ना इत्यस्य स्वरो न शिष्यते, किन्तु तसः एव स्वरः अत्र शिष्यते। सम्यक् कथयति तसः आद्युदात्तश्च इति आद्युदात्तः स्वरः शिष्यते इत्यर्थः। तस्मात् अन्येषां प्रकृते नाम अनुदात्तं पदमेकवर्जं नाम अनुदात्तत्वविधानं भवेत्, परन्तु तत्र अनुदात्तत्वेन न दृश्यते। गृणीत इत्यत्र णी इत्यत्र विद्यमानः यः ईकारः वर्तते सः अनुदात्तत्वेन न चिह्नितः वर्तते मूले, परन्तु गृ इत्यत्र विद्यमानः यः ऋवर्णः वर्तते स च स्वरितत्वेन दृश्यते इत्यपि अस्ति विषयः। अतः वस्तुतः गृणीत इत्यत्र ईकारः तत्र तु अनुदात्तचिह्नं स्थापनीयम् इति अहं चिन्तयामि। आम्, तत्र गृ इत्यत्र वस्तुतः प्रकृतनियमानुसारेण गृ इत्यत्र विद्यमानः रि इति यः वर्णः वर्तते तस्यापि अनुदात्तत्वमेव भवेत्, परन्तु प्रकृते पूर्वपदं यद् वर्तते किम् अभिवृधे तत्र स्थितस्य स्वरस्य प्रभावकारणात् अत्र विद्यमानः ऋवर्णः अपि ऋवर्णः स्वरितत्वं प्राप्नोति इति अस्ति। अतः परन्तु अस्मिन् विषये वयं पश्चात् अग्रे पठिष्यामः।
नाम पूर्वपद स्वरप्रभावकारणात् अग्रे विद्यमानः स्वरः कथं स्वरितत्वं प्राप्नोति इति विषये अग्रे कदाचित् यदा प्रसङ्गः स्यात् तदा द्रक्ष्यामः। समीचीनम्। इति एतावान् विशेषः अनुदात्तं पदमेकवर्जम् इति सूत्रे अपि च सतिशिष्टस्वरबलीयस्त्वमन्यत्र विकरणेभ्यति वाच्यम् इति च वार्तिके भवति। अनयोः द्वयोः अपि अपेक्षा अग्रे अग्रे यथा यथा वयं विचारान् करिष्यामः तथा तथा नूनं भविष्यत्येव। समीचीनम्। इदानीं वयम् अग्रिमं सूत्रं पठामः। तत्र व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति। अनुदात्तस्य मूले पश्यामश्चेत् सूत्रं दृश्यते अनुदात्तस्य च यत्रोदात्तलोपः इत्यस्ति। तत्र अनुदात्तं पदमेकवर्जम् इति एकं सूत्रं पठितं खलु। ततः अनन्तरं भवति सूत्रं कर्षात् ततो घञोन्त उदात्तः उञ्छादीनाञ्च ततः परमिदं सूत्रं भवति अष्टाध्याय्याम् अनुदात्तस्य यत्रोदात्तलोपः इति। अनुदात्तस्य इति षष्ठ्यन्तं पदं भवति। च अनुदात्तस्य च यत्रोदात्तलोपः च इति अव्ययं भवति, यत्र इत्यपि अव्ययं भवति। उदात्तलोपः उदात्तस्य लोपः उदात्तलोपः इति प्रथमाविभक्तेः एकवचनान्तं पदं भवति। तत्र सूत्रस्य अर्थः द्रष्टव्यः। ततः पूर्वमपि पश्चात् अत्र किम् अनुवर्तते इति द्रष्टव्यं। कर्षात् ततो घञोन्त उदात्त इत्यतः उदात्तः इत्यनुवर्तते। व्याख्यायामपि अत्र सन्ति केचन विचाराः। ततः पूर्वं प्रकृते सामान्येन सूत्रस्य अर्थम् उदाहरणं च पश्यामः। यस्मिन् उदात्ते परे उदात्तः लुप्यते तस्य उदात्तः स्यात् इत्युच्यते। यस्मिन् अनुदात्ते क्षन्तव्यः यस्मिन् अनुदात्ते नाम यस्मिन् अनुदात्ते परतः सति उदात्तस्य लोपः भवति। एवं खलु। सः अनुदात्तः अपि उदात्तः भवति। एवं खलु। तत्र उदाहरणं पश्यामः। देवीं वाचम् अत्र ङीबुदात्तः। तर्हि प्रकृते देवशब्दः यः भवति मूलतः सः अन्तोदात्तः भवति। तस्मात् ङीप् इति प्रत्ययः विधीयते। एवं खलु। वस्तुतः देवट् इति तिदन्तलक्षणः ङीप् भवति खलु। यदि देवट् इति शब्दः वर्तते परन्तु टित् देव इत्येव अवशिष्यते तस्य। एवं खलु। देवशब्दः अन्तोदात्तः ङीप् प्रत्ययः यः भवति सः अनुदात्तौ सुप्पितौ इत्यनेन अनुदात्तः भवति। एवं खलु। यथा पित् वर्तते तादृशे अनुदात्ते परतः ङीप् इत्यत्र ईकारः अनुदात्तः खलु। अनुदात्तौ सुप्पितौ तादृशे परतः देवशब्दस्य यः अकारः वर्तते तस्य अकारस्य यस्य इत्यनेन लोपः भवति। एवं खलु। एवञ्च अनुदात्ते परतः उदात्तस्य लोपः अत्र जातः वर्तते खलु। सूत्रस्य अर्थः किं कथयति। यस्मिन् अनुदात्ते परे उदात्तः लुप्यते अथ इ इति अनुदात्ते परतः देव इति अन्तोदात्तत्वं यस्य वर्तते तस्य अकारस्य लोपः भवति। सम्यक्। अतः प्रकृतसूत्रेण केन अनुदात्तस्य च यत्रोदात्तलोपः अनुदात्तः यः ङीप् अस्ति केन अनुदात्तौ सुप्पितौ तस्य यः ईकारः तस्य उदात्तत्वं क्रियते। देवी इत्यत्र वकारात् यः ईकारः वर्तते तस्य अनुदात्तत्वं भवति। एवं खलु। तथा द्वितीया विभक्तेः एकवचने देवी अम् अम् इति विभक्तिः आगच्छति। स च कश्चन प्रत्ययः वर्तते। इदानीं यः अम् इति प्रत्ययः वर्तते खलु तस्य यः अकारः वर्तते सः अयम् अकारः
अनुदात्तौ सुप्पितौ सुप् पितौ सुप् इत्यनेन सुप् अस्ति सः इति कृत्वा अनुदात्तत्वं तस्य भवति। सम्यक्। ङीपः तत्र उदात्तत्वं विहितं वर्तते केन अनुदात्तस्य च यत्रोदात्तः। अतः देवी इत्यत्र ईकारः उदात्तः, अम् इत्यस्य अकारः अनुदात्तः, अनयोः पूर्वरूपमेकादेशः भवति। सम्यक्। तर्हि तत्र अग्रे सूत्रं पूर्वमपि अस्माभिः सूत्रं तत् श्रुतमेव, एकादेश उदात्तेन उदात्तः इत्यनेन उदात्तत्वमेव अन्ततः भवति देवीम् इत्यत्र वि इत्यत्र विद्यमानस्य ईकारस्य पूर्वरूपत्वानन्तरमपि तत्र उदात्तत्वमेव भवति। अपि च तत्र अनुदात्तं पदमेकवर्जम्, अतः एकं वर्जम् अत्र उदात्तं विहाय अन्यः यः अवशिष्टः तस्य अनुदात्तत्वं भवति। अतः देवी इत्यत्र यः एकारः वर्तते तस्य अनुदात्तत्वं भवति इति अस्ति विषयः। समीचीनम्। अधुना अत्र व्याख्याता किं कथयति तद् एकवारं पठामः। तत्र देवशब्दः अन्तोदात्तः इत्युक्तं खलु, सः कथं भवति तद् आदौ ग्रन्थकारः कथयन् अस्ति। देशशब्दः इति जातं वर्तते, तत्र परिष्कारः कर्तव्यः। देश इति नास्ति, देव इति अस्ति तत्। देवशब्दः अच् प्रत्ययान्तत्वात्, नाम दिव धातोः अच् प्रत्ययः क्रियते, गुणः क्रियते, देव इति शब्दः साध्यते। एवं खलु, एवं खलु। अतः देवशब्दः अच् प्रत्ययान्तत्वात्, अच् च चित् भवति। चितः इति अग्रे सूत्रं पठिष्यते। चितः इति अन्तोदात्तः। पचादिषु देवट् इति पाठात् टिड्ढाणय इति ङीपः, तदेव शब्दः अत्र मूलतः यद्यपि देव इत्येव, परन्तु सः टित् वर्तते। पचादिषु सः टित्वेन पठितः वर्तते। सम्यक्। कथयति टिड्ढाणय इति ङीप्, तस्य अनुदात्तौ सुप्पितौ इति अनुदात्तत्वे यस्येति इति इकारलोपः भवति। एवं खलु। तत्सर्वम् अस्माभिः विचारितमेव अग्रे किं ननु अनुदात्तस्य इति व्यर्थं, नाम प्रकृतसूत्रे अनुदात्तस्य इति कुतः उच्यते तद्विषये कश्चन विचारः क्रियमाणः अस्ति। कुतः अनुदात्तस्य इति व्यर्थं, न हि आद्युदात्ते स्वरिते वा परे उदात्तलोपः अस्ति, न च प्रसज्यते इति प्रासङ्गः कर्मणि घञ् कर्षात् ततो घञन्तोदात्तः इत्यन्तोदात्तत्वम्। न च प्रसज्यते, ततः किम् उक्तवान् इति प्रासङ्गः कर्मणि घञ् कर्षात् ततो घञन्तोदात्तः इति अन्तोदात्तत्वम्। उपसर्गस्य घञ्यमनुष्यबहुलम् इति उपसर्गस्य दीर्घः तं वहति इति प्राघिताद्यत् तित्वात् स्वरितः, तस्मिन् परे यस्येति च इति लोपः। अत्र स्वरिते परे उदात्तलोपः अस्त्येवेति वाच्यं। स्वरिते हि विधीयमाने परिशिष्टम् अनुदात्तं पदमेकवर्जम् इति अनुदात्तं तत् कुतः उदात्तलोपः इति चेत् सत्यं, नाम एषः पूर्वपक्षः अत्र उपस्थापितः, तस्य अर्धाङ्गीकारत्वेन इति चेत् सत्यम् इत्युक्त्वा तस्य समाधानम् इदानीम् अग्रे उच्यमानं वर्तते। किं मा हि क्षुधाम् इत्यत्र दुहेर्लुङात्मने पदमातां, नाम आताम् इति प्रत्ययः भवति आत्मनेपदे, शल इगुपदः क्षः इति चिलेः क्षः आताम् इत्येतस्य तास्यनुदात्तिं गितुदुपदेशात् इति लसार्वधातुकम् अनुदात्तत्वम्। क्षः प्रत्ययस्वरेण उदात्तः, क्षस्याचि क्यस्याचि इत्यकारलोपः। अत्र कर्षात् ततो घञन्तो उदात्तः इत्यस्य अन्तः इत्यधिकारात् अन्त्योदात्तत्वं स्यात्, सति त्वस्मिन्नादेर्भवति। एवं खलु। अनुदात्तस्य च यत्रोदात्तलोपः इत्यत्र अनुदात्तग्रहणम् आदाय खलु अयं सर्वोपि विचारः क्रियमाणः अस्ति। अग्रे गच्छति ननु यत्रोदात्तलोपः इत्युच्यमाने कथम् अन्त्यस्य प्रसङ्गः, न हि तदुदात्तलोपस्य निमित्तमिति चेत् तर्हि आदेरपि प्राप्नोति, तस्याप्युदात्तलोपं प्रत्यनिमित्तत्वात् उदात्तलोपं प्रति अनिमित्तत्वात्। सस्याचि इत्यादौ
पूर्वमपि यस्याच् इति जातमस्ति, क्सस्याच् इति अस्ति खलु सूत्रम्। अस्तु, क्सस्याच् इत्यजादौ प्रत्यये विधानात्। तस्माद् यत्र प्रत्यये उदात्तलोपः तत्सम्बन्धिनो अनुदात्तस्य उदात्तः भवति इति सूत्रार्थेन अन्ताधिकारात् अन्त्यस्य प्रसङ्गः। यदि तु निमित्तत्व अनादरेण यत्रानुदात्ते परतः उदात्तलोपः तस्य उदात्तो भवति इति सूत्रार्थः, तदा अनुदात्तस्य इति न वक्तव्यम्, अन्त्यस्य प्रसङ्गाभावात्। न च माहि क्षुधाताम् इत्यत्र तिङतिङः इति निघातः स्यादिति वाच्यं हि च इति निषेधात् इति विचारः प्रकृते उद्ग्रन्थस्थः कृतः वर्तते। शेखरे एते विचाराः भवन्ति, मा क्षुधाम् इत्यादि शेखरे अपि तत्र भाष्यात् एते विचाराः अत्र प्रकटिताः वर्तन्ते। नाम अनुदात्तस्य इति पदवैयर्थ्यं पूर्वपक्षिणा अत्र उपस्थापितं, तस्य च विविधाभिः युक्तिभिः प्रकृते समाधानं कृतं वर्तते। भाष्यादिग्रन्थम् आदाय भाष्यात् शेखरे लिखितं वर्तते। शेखरात् अत्र सुबोधिनीकारेण अत्र यथावत् इदं प्रतिपादितं वर्तते। अत्र यावत् शक्यं चिन्तनं कर्तुं शक्यते, विषयस्य अवगमनाय यत्नः कर्तुं शक्यते। मूले सूत्रं सूत्रार्थः तस्य उदाहरणे च प्रवृत्तिः या अस्ति सा तु अस्माभिः अत्र चर्चिता एव। अतः अलम् अस्मिन् सूत्रे अधिकेन विचारेण अधुना वयम् अग्रिमं सूत्रं प्रति अत्र गच्छामः। अग्रे तत्र सूत्रं भवति व्याख्याता तु तत्र मध्ये सूत्रं विचारं कुर्वन्नस्ति, वयं ततः पूर्वम् अत्र विचारं कुर्मः। षष्ठाध्यायस्य प्रथमपादस्य 22-द्विशततमं सूत्रं भवति। चौ इति तत्र इदं सूत्रं उपान्तिमं सूत्रं भवति। प्रथमाध्याये चौ समासस्य इति तत्र ततः अग्रे उच्यते। तदनन्तरं द्वितीयस्य पादस्य आरम्भः भवतु नाम तत्र प्रकृते किं किम् अनुवर्तते, कीदृशम् इदं पदम् इति चेत् सप्तमी विभक्तेः एकवचनान्तम् इदं पदं भवति, एवं खलु। चौ इति सप्तमीविभक्तेः एकवचनं चेत् तर्हि मूलम् अत्र भवति चि इति, तस्य सप्तमीविभक्तेः एकवचनान्तम् इदं भवति। कर्षात् त्वतो घञन्त उदात्तः इत्यस्मात् उदात्तः इत्यनुवर्तते। अन्तोऽन्त्याः इत्यतः च अन्तः इति च अनुवर्तते। अन्तोऽवत्याः इति सूत्रम्। आम्, तर्हि कः सूत्रार्थः उच्यते मूले इति चेत् लुप्ताकारे अञ्चतौ परे पूर्वस्य अन्तोदात्तः स्यात् इत्युच्यते। लुप्ताकारे नाम अञ्चतौ इत्येतस्य विशेषणं किम् उक्तं वर्तते? लुप्ताकारे लुप्तः वर्तते अकारः, यस्य धातोः एतादृश अञ्चधातौ परतः पूर्वस्य तत्र अन्तोदात्तत्वं भवति। अतः प्रकृते चि इत्यनेन नाम चौ इति इत्यनेन प्रकृते तत्र लुप्ताकारः अञ्चधातुः गृहीतः वर्तते। अञ्चु गतिपूजनयोः इति भवति खलु। अतः चु इति यदि मूलशब्दः अपि अत्र गृहीतः तस्य सप्तम्यन्ततया अत्र चौ इति पदं ग्राह्यम् इति अहं चिन्तयामि। नाम अञ्च इत्यत्र यदा
अकारस्य लोपः भवति, अनुनासिकस्यापि लोपः भवति, तदा किम् अनुबन्धसहितः धातुः कः अवशिष्यते? चु। तस्य सप्तमीविभक्तेः इदम् एकवचनं। मया चि इति पूर्वमुक्तं तन्न युज्यते। चु इत्यस्य एव सप्तमीविभक्तेः एकवचनान्तमिदं पदं भवति। समीचीनम्। अग्रे कथयति, व्याख्याता इङ्गितं करोति, उदात्तनिवृत्तीति मूले कथयति, उदात्तनिवृत्तिस्वरापवादः। सम्यक्। तत्र पूर्वसूत्रं वर्तते खलु, अनुदात्तस्य च यत्रोदात्तलोपः, एतेन क्रियते यः अनुदात्तस्थानीयस्य उदात्तस्य उदात्तविधानम्, अनुदात्तस्थानीयोदात्तविधानं यत् तेन क्रियते, केन? अनुदात्तस्य यत्रोदात्तलोपः, तस्यायम् अपवादः वर्तते। तेन किमुच्यते? यस्मिन् अनुदात्ते परे उदात्तः लुप्यते तस्य उदात्तः स्यात्। एवं खलु? देवीं वाचं तत्र तस्य उदात्तस्य देवीं वाच, देवी इत्यत्र ईकारस्य उदात्तविधानं खलु कृतम्, अतः शेषनिघातः तत्र जातः। तर्हि प्रकृते किमुच्यमानमस्ति? उदात्तनिवृत्तिस्वरापवादः। एवं खलु? उदात्तस्य निवृत्तिः आदौ अनुदात्तस्य यत्रोदात्तलोपः इत्यनेन क्रियते, एवं खलु? तदनन्तरम् उदात्तनिवृत्तिस्वरापवादः, तदनन्तरं तस्य उदात्तस्वरः, नाम यस्मिन् परतः लुप्यते तस्य उदात्तस्वरः खलु विधीयते, तस्य अयम् अपवादः। तर्हि अत्र किमुच्यमानमस्ति? लुप्ताकारे अञ्चतौ परे पूर्वस्य अन्तोदात्तः स्यात्, पूर्वस्य अन्तोदात्तविधानं प्रकृते क्रियते इति भावः। एवं किल इत्यस्ति। एतद् अनुदात्तस्य च यत्रोदात्तलोपः इति यदुक्तं तस्यैव इदं नामान्तरं भवति। किम्? उदात्तनिवृत्तिस्वरः। एवं खलु? यतः अनुदात्ते परतः उदात्तस्य निवृत्तिः क्रियते, नाम लोपः क्रियते, पुनः तस्य अनुदात्तस्य उदात्तविधानमपि क्रियते। तस्यैव मध्योदात्तत्वम् इत्यपि व्यवहारः भवितुम् अर्हति। अत्र उदाहरणस्य दर्शनात् पूर्वं व्याख्याता किं कथयन्नस्ति इति पश्यामः। सः कथयति, कृदुत्तरपदप्रकृतिस्वरेण उदात्तस्य अञ्चत्यकारस्य अचः इति सूत्रमस्ति खलु, इति लोपे सति अनुदात्तस्य च, अर्थात् अनुदात्तस्य च यत्रोदात्तलोपः इति सूत्रेण उदात्तः प्राप्तः तस्य अयम् अपवादः इत्यर्थः। तस्य अयम् अपवादः भवति। लुप्ते अकारे अञ्चतौ परे पूर्वस्य अन्तोदात्तः स्यात् इति उच्यते। पूर्वं तु उदात्तनिवृत्ति नाम तस्य उदात्तस्वरस्य निवृत्तिरेव क्रियते स्म, ततः परतः विद्यमानस्य उदात्तस्वरत्वं विधीयते स्म, मानव। अतः प्रकृते तु निवृत्तिः न भवति, परन्तु सः उदात्तः एव भवति। लुप्ताकारे अञ्चतौ परतः पूर्वस्य अन्तोदात्तविधानं क्रियते, न तु तस्य निवृत्तिः भवति, परन्तु चौ परतः एव इत्यपि तत्र अस्माभिः अवधानं कर्तव्यम्। अपि च व्याख्यातृ उक्तं, कृदुत्तरपदप्रकृतस्वरेण उदात्तस्य अञ्चत्यकारस्य, तदा यदा रूपसिद्धिं वयं करिष्यामः तदा तत्र कथं कृदुत्तरपदत्वं भवति, प्रकृतिस्वरत्वं च किं भवति इति सर्वेपि विषयाः ते पुरतः आगमिष्यन्ति। रूपसिद्धिः अस्माभिः कर्तव्या वर्तते, तच्च व्याख्यात्रापि रूपसिद्धिः प्रकृते प्रदर्श्यमाना वर्तते। देवद्रीचिन् अयतदेवयन्तः इत्यत्र देवद्रीचीम् इति प्रयोगः अस्माभिः साधनीयः वर्तते। समीचीनं। तदर्थं तत्र पूर्वं तदेव विश्वग्देवयोश्चटे रज्रञ्चतावप्रत्यये इत्यादीनि यानि विधानानि अस्माभिः शब्दाधिकारे पठितानि तानि प्रकृते स्मर्तव्यानि स्युः। समीचीनम्। अस्तु, तर्हि सूत्रं पठितं, सूत्रार्थः पठितः, कस्य अयम् अपवादः भवति इति विषयः अपि अत्र स्फुटीकृतः।
इतः अग्रे विषयं वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलम्। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ती च निर्गुण्यैर्महर्षिभिरहरदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तराम्। एवञ्च साधारणस्वरप्रकरणस्य अस्य अस्माकं क्रमे द्वितीय एष पाठः सम्पन्नतां गतः। अग्रिमे पाठे पुनः उपस्थिताः भविष्यामः। नमः सर्वेभ्यः श्रोतृभ्यः।